गन्धपुष्पे ह्रीं श्रीं चण्डायै नमः एते गन्धपुष्पे ह्रीं श्रीं चण्डवत्यै नमः एते गन्धपुष्पे ह्रीं श्रीं चण्डै नमः एते गन्धपुष्पे ह्रीं श्रीं महामायायै नमः एते गन्धपुष्पे ह्रीं श्रीं महायोगाय नमः ह्रीं श्रीं प्रियंकर्यै नमः एते गन्धपुष्पे ह्रीं श्रीं बल विकरण्यै नमः एते गन्धपुष्पे ह्रीं श्रीं बल प्रमथिन्यै नमः एते गन्धपुष्पे ह्रीं श्रीं सर्वभूत दमन्यै नमः एते गन्धपुष्पे ह्रीं श्रीं उमायै नमः एते गन्धपुष्पे ह्रीं श्रीं तारायै नमः एते गन्धपुष्पे ह्रीं श्रीं निद्रायै नमः एते गन्धपुष्पे ह्रीं श्रीं महानिद्रायै नमः एते गन्धपुष्पे ह्रीं श्रीं विजयायै नमः एते गन्धपुष्पे ह्रीं श्रीं जयायै नमः एते गन्धपुष्पे ह्रीं श्रीं शैलपुत्रै नमः एते गन्धपुष्पे ह्रीं श्रीं चण्डघण्टायै नमः एते गन्धपुष्पे ह्रीं श्रीं